सर्वेभ्यो नमः। प्रथमं मङ्गलश्लोकम् उक्त्वा अनन्तरं वदामि। सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थकत्वं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। मम अदृश्याः संस्कृतबान्धवाः, ममापि एषः कश्चन विशिष्टः अवसरः अस्ति। बहोः कालात् एवं किञ्चित् पाठनीयम् इति अपेक्षा आसीत्। तस्य इदानीम् अवसरः लब्धः अस्ति। किञ्चित् पाठयितुम् उद्युक्तः अस्मि। पाठयितुं कः भागः स्वीकर्तव्यः, किं काव्यं स्वीकर्तव्यम् इति यदा विषयः मनसि आगतः, बहवः पर्यायाः आसन्, किन्तु बहवः नारायणीयं काव्यं भवतु इति अपेक्षां कृतवन्तः। तदर्थम् अस्य नारायणीयकाव्यस्य केचन भागाः अत्र पाठनाय स्वीकृताः सन्ति। भवन्तः जानन्ति एव, केरलीयः मेप्पत्तूरु नारायण भट्टतिरिः एतस्य काव्यस्य रचनं कृतवान्। नारायण भट्टतिरिः इति, नारायण भट्टाद्रिः इति, नारायण भट्टः इति वा तस्य नाम भिन्नभिन्नप्रकारेण श्रूयते। सोऽयं नारायण भट्टः उत्तमकोटिकः कविः अपि, विशिष्य सः वैयाकरणः अपि। सः अनेकान् ग्रन्थान् रचितवान्। प्रायः 20 ग्रन्थान् सः रचितवान्। नारायणीयं यथा अस्ति तथैव रामकथा, शूर्पणखा प्रलापः, मृगमोक्षप्रबन्धः इत्यादि बहूनि काव्यानि सन्ति। विशिष्य नारायणीयं तस्य काव्येषु अत्यन्तं प्रसिद्धम्। तथैव सः महान् वैयाकरणः अपि। तेन व्याकरणशास्त्रे प्रक्रियासर्वस्वम् इत्यपि कश्चन ग्रन्थः रचितः। यः ग्रन्थः अत्यन्तं प्रसिद्धः अस्ति। अस्मिन् नारायणीयमहाकाव्ये सः भगवतः श्रीमन्नारायणस्य स्तोत्रं करोति। अस्य नाम नारायणीयम् इति यदस्ति, एतद् अंशद्वयेनापि सार्थकम् इति। एकं तु भगवन्तं नारायणम् अधिकृत्य लिखितम् इदं काव्यम्, अतः नारायणसम्बद्धमस्ति, अतः नारायणीयमस्ति। द्वितीयञ्च अस्य लेखकोऽपि नारायणः अस्ति, अतः नारायणप्रणीतत्वात्, नारायणविषयकत्वात् उभयतापि इदं नारायणीयम् इति सार्थकं नाम अस्ति। वयं जानीमः, भगवान् व्यासमहर्षिः भागवतमहाकाव्ये भगवतः श्रीमन्नारायणस्य विस्तृतं वर्णनं कृतवान् अस्ति। तस्य लीलानां वर्णनं कृतवान् अस्ति। तानेव अंशान् स्वीकृत्य, तन्नाम भागवतमहाकाव्यस्य विषयानेव स्वीकृत्य अत्र नारायणभट्टः
स्वीयं काव्यं प्रणीतवान् अस्ति। किन्तु विशेषः एषः अस्ति, अत्र संक्षेपरूपेण अस्ति। श्रीमद्भागवतं तु अत्यन्तं विस्तृतं काव्यं, पुराणं वयं जानीमः, किन्तु अयं ततः सङ्ग्रहं कृतवान् अस्ति। प्रायः 1000 पुनः 50 श्लोकैः सामान्यतः सः इदं काव्यं रचितवान् अस्ति। यथा भागवते क्रमः अस्ति, सामान्यतः तेन एव क्रमेण सः विषयस्य अग्रे नयनं कृतवान् अस्ति। एवं श्रूयते अस्य नारायणभट्टस्य तीव्रः वातरोगः आसीत्। तदनन्तरं सः एतस्य काव्यस्य प्रणयनस्य आरम्भं कृतवान्। प्रतिदिनं 10 श्लोकान् विरचय्य श्लोकदशकं सः गुरुवायूरप्पस्य पुरतः निवेदयति स्म। एवं 100 दशकानां समर्पणस्य अनन्तरं तस्य रोगः पूर्णतया निवारितः अभवत् इति श्रूयते। अतः अधुनापि प्रतीतिरस्ति, यस्य कस्यचित् अनारोग्यमस्ति चेत् नारायणीयस्य पठनं क्रियताम् इति अभिज्ञाः वदन्ति। यद्यपि संस्कृतजगति एतस्य ग्रन्थस्य महान् प्रचारः अस्ति एव, तथापि विशिष्य केरले एतस्य नितरां प्रचारः अस्ति। अहं श्रुतवान्, गृहे गृहे एतस्य पारायणस्य अभ्यासः भवति इति। स्यादपि उत्तमकाव्यदृष्ट्या तथैव एकया दृष्ट्या स्तोत्रदृष्ट्यापि। इदं स्तोत्रकाव्यं भक्तिकाव्यम् इत्यपि प्रसिद्धमस्ति, तस्मात् कारणात् एतस्य पठनस्य परम्परा अस्ति इति श्रूयते। वयम् अस्य महाकाव्यस्य कांश्चिदेव भागान् स्वीकृत्य अत्र पठितुं प्रयत्नं कुर्मः। ममापि अस्मिन् काव्ये विशेषपरिश्रमः अस्ति इति नास्ति, क्रमशः वयं पठन्तः गच्छामः। सर्वादौ मङ्गलाचरणम् अस्माकं क्रमः अस्ति। भगवतः ध्यानं कृत्वा मङ्गलम् आचरति कविः। सः वदति, सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्याम् निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। कविः अत्र ब्रह्मतत्त्वस्य वर्णनं करोति। वेदान्तिनः अद्वैतिनः परब्रह्म इति यद्वदन्ति, तद् ब्रह्मतत्त्वं यदस्ति तत् कथमस्ति इति चेत् सान्द्रानन्दावबोधात्मकम्। सान्द्रशब्दस्य घनीभूतः इत्यर्थः। सान्द्रानन्दात्मकः तथैव सान्द्र अवबोधात्मकः। ब्रह्मतत्त्वं यदस्ति इदं तु सान्द्रानन्दावबोधात्मकम्। नाम ब्रह्मतत्त्वस्य स्वरूपमस्ति, तत् आनन्दात्मकमस्ति, ज्ञानात्मकं च अस्ति, तच्च सान्द्रमस्ति। अतः सान्द्रानन्दावबोधात्मकम् अस्ति इदं ब्रह्मतत्त्वम्। तथैव इदं ब्रह्मतत्त्वं यदस्ति
कथमिव अस्ति काञ्चित् उपमां दर्शयतु इति अपेक्षां करोति चेत् कविः वदति उपमा दातुं न शक्या। किमर्थमिति चेत् इदमस्ति अनुपमितं, केनापि उपमा कर्तुं न शक्यते तादृशं तत्त्वमिदम्। अग्रे अस्ति कालदेशावधिभ्यां निर्मुक्तम्, अस्य अत्र अन्वयः। इदं ब्रह्मतत्त्वं यदस्ति कालदेशावधिभ्यां निर्मुक्तमस्ति। अस्मिन् जगतीतले ये वयं भवामः अथवा यद्यत् भवति तद् जन्तुजातं स्यात् वस्तुजातं स्यात् यत्किमपि भवतु तत्सर्वमपि कालदेशाभ्यां बद्धमेव भवति। कालदेशयोः बन्धनं विना किमपि भवितुमेव नार्हति। उदाहरणार्थं कस्यचित् नाम उच्यते गोविन्दः इति नाम उच्यते चेत् सः कः कुत्र अस्ति इति प्रश्नः भवति। गोविन्दः अस्ति इति वदति चेत् अस्ति, कश्चन कालः अस्ति, वर्तमानकालः। गोविन्दः आसीत् इति वदति चेत् भूतकालः। गोविन्दः भविष्यति इति वदति चेत् भविष्यत्कालः। इत्युक्ते कस्मिंश्चित् कालघट्टे तेन भवितव्यमेव, सः कालेन सम्बद्धः अस्ति। एवमेव देशेन सह अपि सम्बद्धः अस्ति, कुत्रचित् सः स्यादेव। किन्तु ब्रह्मतत्त्वस्य कालदेशयोः बन्धनं नास्ति। नाम तद् ब्रह्मतत्त्वं सर्वस्मिन्नपि काले सर्वस्मिन्नपि देशे भवत्येव। अतः तत् कालदेशावधिभ्यां निर्मुक्तमस्ति। तथैव तत् नित्यमुक्तम् अस्ति, तस्य बन्धनमेव नास्ति, नित्यमुक्तम् अस्ति। तर्हि एतादृशस्य ब्रह्मणः भासः कथं भवति इति चेत् निगमशतसहस्रेण निर्भास्यमानम्। निगमः नाम वेदः, उपनिषदः, एते सर्वेपि निगमशब्देन उच्यन्ते। तं निगमशतसहस्रेण नाम बहुसंख्याकाभिः उपनिषद्भिः परब्रह्मतत्त्वस्य भासनं क्रियते। अतः निगमशतसहस्रेण निर्भास्यमानमस्ति इदं ब्रह्मतत्त्वं, प्रतीतिगोचरं क्रियते, भास्यमानम् इत्युक्ते। एतादृशं ब्रह्मतत्त्वम् अस्पष्टं दृष्टमात्रे, कदाचित् दृष्टं भवति। उपनिषदः ब्रह्मतत्त्वं भासयन्ति, तद् दृष्टमात्रम् अस्ति चेदपि तर्हि अपि तद् अस्पष्टमेव भवति। दृष्टमात्रेपि अस्पष्टम्, अस्पष्टं दृष्टमात्रे। पुनः पुनः उरुपुरुषार्थकत्वम्, उरुपुरुषार्थात्मकम्। चत्वारः पुरुषार्थाः सन्ति। तत्र श्रेष्ठः पुरुषार्थः नाम मोक्षः, सः एव उरुपुरुषार्थः। ब्रह्मणः स्वरूपमस्ति उरुपुरुषार्थकत्वम्, उरुपुरुषार्थात्मकम् अस्ति ब्रह्मतत्त्वम्। एतादृशं ब्रह्मतत्त्वम् अस्पष्टम् इत्यादिकं वर्णितमस्ति। किन्तु अस्माकं सौभाग्यं हन्तभाग्यं जनानां, हा हन्त जनानाम् इदं सौभाग्यमस्ति। किं भाग्यमस्ति इति चेत् एतादृशम् अस्पष्टमपि ब्रह्मतत्त्वं साक्षात् गुरुपवनपुरे तावत् भाति। गुरुपवनपुरं गुरुवायूरुनगरं यदस्ति तत्र तस्य अधीशत्वेन गुरुवायूरुपुराधीशत्वेन अस्य ब्रह्मणः साक्षात् स्वरूपं वयं द्रष्टुं शक्नुमः। श्रीमन्नारायणः तत्र स्वयं दृश्यते, भक्तानां दृष्टिगोचरः तत्र भवति। इदमस्ति अस्माकम् अहो भाग्यं, हन्त भाग्यं जनानाम्।
हन्त इति एकम् अव्ययम्। विषादप्रसङ्गेऽपि तस्य प्रयोगः क्रियते। हा हन्त हन्त नलिनीं गज उज्जहार इत्यत्र तु हन्त इति अव्ययस्य प्रयोगः अस्ति विषादार्थके, किन्तु अत्र सन्तोषार्थके अस्य प्रयोगः अस्ति। जनानां हा हन्त इदं भाग्यमस्ति, गुरुपवनपुरे साक्षात् भाति इदं ब्रह्मतत्त्वम् इति सः आरम्भे मङ्गलाचरणं करोति। यतः इदं परब्रह्मतत्त्वं साक्षात् गुरुपवनपुरे भाति, अतः हे जनाः स च गुरुपवनपुराधीशः भवद्भिः सेव्यताम्, अहमपि सेवे इति तस्य कथनस्य तात्पर्यमस्ति। एवं मङ्गलाचरणं कृत्वा अनन्तरं कविः भागवतस्य कथामेव स्वीकृत्य विवृणोति। आरम्भे सृष्टिः कथं जाता इत्यादिकं विवरणं विस्तरेण कृतमस्ति। वयं तान् अंशान् परित्यज्य अतीव कथारूपेण यद् आकर्षकमपि अस्ति तादृशान् भागान् कांश्चित् स्वीकृतवन्तः स्मः। तत्र प्रायः एकः प्रसङ्गः तो एका घटना तेन दशभिः श्लोकैः वर्ण्यते। दशकम् इत्येव प्रसिद्धम्। यद्यपि दशकम् इति सः लिखति प्रथमं दशकं, द्वितीयं दशकं, तृतीयं दशकम् इति, किन्तु सर्वत्र प्रतिप्रकरणं 10 एव श्लोकाः सन्ति इत्यपि न। कुत्रचित् श्लोकसङ्ख्यायां भेदः अस्ति, 12 श्लोकाः अपि सन्ति, कुत्रचित् 9 श्लोकाः अपि सन्ति। अस्तु नाम तो सामान्यतः 10 श्लोकानां कश्चन गुच्छः अस्ति। तत्र वयमिदानीं सप्तदशं दशकं 17th चाप्टर् इति वक्तुं शक्नुमः। 17 दशकं यदस्ति तस्य इदानीं पठनं कुर्मः। इदं 17 दशकं यदस्ति अस्मिन् दशके ध्रुवचरितस्य वर्णनं कृतमस्ति। ध्रुवस्य कथां वयं जानीमः एव, तथापि अत्र पुनः पठामः। 17 दशके ध्रुवचरितवर्णनम् इति अस्ति। तत्र प्रथमः श्लोकः एषः अस्ति। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा, अन्या सुनीतिरिति भर्तुरनादृता सा, त्वामेव नित्यमगतिः शरणं गताभूत्। उत्तानपादनृपतेः मनुनन्दनस्य जाया बभूव सुरुचिः नितराम् अभीष्टा, अन्या सुनीतिः इति भर्तुः अनादृता सा, त्वाम् एव नित्यम् अगतिः शरणं गता अभूत् इति पदविभागः। कश्चन मनुः आसीत्। तस्य मनोः नन्दनः, नन्दनः नाम पुत्रः, मनोः पुत्रः उत्तानपादः। पुराणेषु एवं कथ्यते, सम्पूर्णं जगत् ब्रह्मा स्वयं न सृष्टवान्, सः मनून् सृष्टवान्। अतः वैवस्वतमनुः, चाक्षुषमनुः इत्येवं बहवः मनवः सन्ति। तेषु कश्चन मनुः, तस्य मनोः नन्दनः, नन्दनः नाम पुत्रः इत्यर्थः, मनोः नन्दनः आसीत् उत्तानपादः इति
नृपतिः उत्तानपादनामकः राजा आसीत् तस्य जाया बभूव सुरुचिः नितराम् अभीष्टा तस्य सुरुचिः इति नाम काचित् जाया बभूव विशेषः अस्ति सा जाया पत्नी सुरुचिः उत्तानपादस्य नितराम् अभीष्टा आसीत् सा तस्य अत्यन्तं प्रिया आसीत् अन्यापि पत्नी आसीत् अन्या सुनीतिरिति भर्तुः अनादृता सा भर्तुः अनादृता पत्युः आदरपात्रता न गता तादृशी सुनीतिः अपि अन्यापि पत्नी तस्य आसीत् यतः सा सुनीतिः पत्या अनादृता आसीत् तदर्थं सा नितरां दुःखिता आसीत् सा चिन्तितवती पतिः मम विषये आदरं न करोति तर्हि कं शरणं गच्छामि इति चिन्तयित्वा सा भगवन्तं श्रीमन्नारायणमेव शरणं गता आसीत् यतः तस्याः अन्या गतिः नासीत् अतः सा अगतिः सा श्रीमन्नारायणमेव शरणं गता अभूत् प्रायः अत्र सर्वान् श्लोकान् अपि कविः भगवन्तं श्रीमन्नारायणम् उद्दिश्य एव वदति अतः सः इदानीम् अत्र वदन् अस्ति हे गुरुवायूरुपुराधीश सा सुनीतिः अगतिः सुनीतिः नित्यम् अगतिः सुनीतिः त्वामेव शरणं गता अभवत् त्वां भवन्तम् उद्दिश्य इति श्रीमन्नारायणम् उद्दिश्य वदन् अस्ति सा भवन्तमेव शरणं गता अभवत् इति श्लोकस्य तात्पर्यम् सुरुचिः प्रथमा सुरुचिः सुरुच्याम् उत्तानपादस्य महती रुचिः आसीत् सा एव तस्य प्रिया आसीत् सुनीतिः तु अनादृता आसीत् तस्मात् कारणात् सा भवन्तं श्रीमन्नारायणमेव शरणं गता अभूत् इति प्रथमः श्लोकः